ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। ॐ नमो नारायणाय। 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 ॐ ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम, सुप्रभातम। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। Yesterday we covered from the 15th to the 30th, rather 16th to the 30th. We will chant the 15th shloka and then up to 30th. From 15th to 30th we will chant together and then proceed further. Lokadhyakshah suradhyaksho dharmadhyakshah कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः सर्गोद्धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमानमेयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः
हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः. Till here we have covered. Continuing. अमृतांशूद्भवो भानुः अमृतांशूद्भवो भानुः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्य औषधं जगतस्सेतुः औषधं जगतस्सेतुः औषधं जगतस्सेतुः सत्यधर्मपराक्रमः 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 औषधं जगतस्सेतुः सत्यधर्मपराक्रमः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतस्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः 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 पवनः पावनो नलः पवनः पावनो नलः
पवनः पावनो नलः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो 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 नैकमायो महाशनः नैकमायो महाशनः नैकमायो महाशनः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् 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 अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्. At the end, jit, that t should be pronounced that way. Otherwise, we won't even know that whether the t is added. If you say sahasrajidanantajit, it looks very abrupt. It looks cut abruptly, and the t doesn't find its proper place. Therefore, we usually chant sahasrajidanantajit. युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्. इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः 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 क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो
विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः. Now remember, achyutah, not achyutah. Very, very common universal mistake. We have to correct it consciously. Alright? And prathitah, not pratitah. Pratitah is wrong. Prathitah. Please be careful. Achyutah prathitah pranaha. Achyutah prathitah pranaha. Achyutah prathitah pranaha. Pranado vasavanujah. Pranado vasavanujah. Pranado vasavanujah. Achyutah prathitah pranah pranado vasavanujah. Apam nidhiradhishthanam. Apam nidhiradhishthanam. Apam nidhiradhishthanam. Apramattah pratisthitah. Apramattah pratisthitah. Apramattah pratisthitah. Please make a clear note how I join both of them. Apam nidhiradhishthanam apramattah pratisthitah. Apam nidhiradhishthanam apramattah pratisthitah. Achyutah prathitah pranah pranado vasavanujah. Apam nidhiradhishthanam apramattah pratisthitah. Skandadharo dhuryo. Skandadharo dhuryo. Skandadharo dhuryo. Varado vayuvahanah. Varado vayuvahanah. Varado vayuvahanah. Skandadharo dhuryo. Varado vayuvahanah. Vasudevo brihadbhanuhu. Vasudevo brihadbhanuhu. Vasudevo brihadbhanuhu. Adidevah purandarah. Adidevah purandarah. Adidevah purandarah. Vasudevo brihadbhanuradidevaः purandarah. Skandadharo dhuryo. Varado vayuvahanah. Vasudevo brihadbhanuradidevaः purandarah. Ashokastaranastarah. Ashokastaranastarah. Ashokastaranastarah.
शूरशौरिर्जनेश्वरः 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 अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलशतावर्तः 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 पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारशूरशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः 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 पद्मगर्भशरीरभृत् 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 पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत्. Now here please note mahardhirruddho vriddhatma. That riddho, there is also a refa there, so it must be properly emphasized. Mahardhirruddho vriddhatma. I hope you remember. Please don't bring the foreign style of ra. Alright, it should be the Indian style. Mahardhirruddho vriddhatma. Mahardhirruddho vriddhatma. Mahakshogarudadhvajah. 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 Mahardhirruddho vriddhatma. Mahakshogarudadhvajah. Padmanabhoravindakshah padmagarbhasharirabhrit. Mahardhirruddho vriddhatma. Mahakshogarudadhvajah. Atulasharbho bhimah. Atulasharbho bhimah. Atulasharbho bhimah. Samayagno havirharihi. Samayagno havirharihi. Samayagno havirharihi. Atulasharbho bhimas samayagno havirharihi. Sarvalakshana-lakshanyo. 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 Lakshmivan samitinjayah.
लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो विक्षरो रोहितो मार्गो विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो महीधरो महाभागो महीधरो महाभागो remember महीधरो महाभागो महीधरो महाभागो महीधरो महाभागो वेगवानमिताशनः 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 महीधरो महाभागो वेगवानमिताशनः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः. Now here please note the visarga after first word is followed by ksho, ksha akshara. Therefore visarga must be fully chanted, which is indicated by one comma there. All right, please listen. Udbhavah क्षोभणो देवः उद्भवः क्षोभणो देवः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः. The lot of breath required. All right. So remember the tip I gave. One dot before the line indicates you have to take a little extra breath. Every line you have to take, but extra breath. All right. Udbhavah kshobhano deva shri garbhav parameshwarah karanam karanam karta karanam karanam karta karanam karanam karta vikarta गहनो गुहः विकर्ता गहनो गुहः विकर्ता गहनो गुहः
karanam karanam karta vikarta gahano guhaha udbhavah क्षोभणो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः व्यवसायो व्यवस्थानः व्यवसायो व्यवस्थानः स्थान संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः. It can also be chanted samsthana. That is probably a preferred way of chanting. Vyavasayo vyavasthanas samsthanasthanado dhruvaha parardhif paramaspashtaha parardhif paramaspashtaha parardhif paramaspashtaha तुष्टः पुष्टः शुभेक्षणः तुष्टः पुष्टः शुभेक्षणः तुष्टः पुष्टः शुभेक्षणः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो रामो विरामो विरजो रामो विरामो विरजो मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः. This line also, lot of prana shakti is required. Vaikunthah purushah pranaha Vaikunthah purushah pranaha pranadah
प्रणवः पृथुः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः. Today's 15 shlokas we have completed. Yesterday I had mentioned that there is going to be a very important announcement. What I felt, I will give that announcement as a separate video after today's class, immediately after that, so that you can share that particular video separately with all your contacts. It will be independent. It will not disturb the class. All right. So now, according to our regular class, this one, we will chant from 31 to 45 together, and then we will cut the video here after that chanting, and then you will get the announcement as a separate video.
Again, with some display which I want you to definitely watch. Right? Okay. Now we will go to shloka number 31 and chant together. All right. अमृतांशूद्भवो भानुशशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः।
ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ।